नमो हनुमते तुभ्यम् नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो हनुमते तुभ्यम् नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो हनुमते तुभ्यम् नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो हनुमते तुभ्यम् नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः नमो हनुमते तुभ्यम् नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामस्याय च ते नमः